श्रीमहालक्ष्म्यष्टकम् यस्याः कटाक्षमात्रेण ब्रह्मरुद्रेन्द्रपूर्वकाः सुराः स्वीयपदान्यापुः सा लक्ष्मीर्मे प्रसीदतु। यानादिकालतो मुक्ता सर्वदोषविवर्जिता अनाद्यनुग्रहाद् विष्णोः सा लक्ष्मीर्मे प्रसीदतु। देशतः कालतश्चैव संव्याप्ता च तेन या तथाप्यनुगुणा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। ब्रह्मादिभ्योऽधिकं पात्रं केशवानुग्रहस्य या जननी सर्वलोकानां सा लक्ष्मीर्मे प्रसीदतु। विश्वोत्पत्तिस्थितिलया यस्या मन्दकटाक्षतः भवन्ति वल्लभा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। यदुपासनया नित्यं भक्तिज्ञानादिकान् गुणान् समाप्नुवन्ति मुनयः सा लक्ष्मीर्मे प्रसीदतु। अनालोच्यापि यज्ज्ञान मीसादन्यत्र सर्वदा समस्तवस्तुविषयं सा लक्ष्मीर्मे प्रसीदतु। अभीष्टदाने भक्तानां कल्पवृक्षायिता तु या सा लक्ष्मीर्मे ददात्विष्टं यजुषङ्घसमर्चिता। एतल्लक्ष्म्यष्टकं पुण्यं यः पठेत् भक्तिमान् नरः भक्तिज्ञानादि लभते सर्वान् कामानुवाप्नुयात्। वैष्णवेभ्यः प्रदातव्यमेतत् स्तोत्रं प्रयत्नतः अवैष्णवाय यो दद्यात् मोहात् स ब्रह्मः भवेत्। यस्याः कटाक्षमात्रेण ब्रह्मरुद्रेन्द्रपूर्वकाः सुराः स्वीयपदान्यापुः सा लक्ष्मीर्मे प्रसीदतु। यानादिकालतो मुक्ता सर्वदोषविवर्जिता अनाद्यनुग्रहाद् विष्णोः सा लक्ष्मीर्मे प्रसीदतु। देशतः कालतश्चैव संव्याप्ता च तेन या तथाप्यनुगुणा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। ब्रह्मादिभ्योऽधिकं पात्रं केशवानुग्रहस्य या जननी सर्वलोकानां सा लक्ष्मीर्मे प्रसीदतु। विश्वोत्पत्तिस्थितिलया यस्या मन्दकटाक्षतः भवन्ति वल्लभा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। यदुपासनया नित्यं भक्तिज्ञानादिकान् गुणान् समाप्नुवन्ति मुनयः सा लक्ष्मीर्मे प्रसीदतु। अनालोच्यापि यज्ज्ञान मीसादन्यत्र सर्वदा समस्तवस्तुविषयं सा लक्ष्मीर्मे प्रसीदतु। अभीष्टदाने भक्तानां कल्पवृक्षायिता तु या सा लक्ष्मीर्मे ददात्विष्टं यजुषङ्घसमर्चिता। एतल्लक्ष्म्यष्टकं पुण्यं यः पठेत् भक्तिमान् नरः भक्तिज्ञानादि लभते सर्वान् कामानुवाप्नुयात्। वैष्णवेभ्यः प्रदातव्यमेतत् स्तोत्रं प्रयत्नतः अवैष्णवाय यो दद्यात् मोहात् स ब्रह्मः भवेत्। यस्याः कटाक्षमात्रेण
ब्रह्मरुद्रेन्द्रपूर्वकाः सुराः स्वीयपदान्यापुः सा लक्ष्मीर्मे प्रसीदतु। यानादिकालतो मुक्ता सर्वदोषविवर्जिता अनाद्यनुग्रहाद् विष्णोः सा लक्ष्मीर्मे प्रसीदतु। देशतः कालतश्चैव संव्याप्ता च तेन या तथाप्यनुगुणा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। ब्रह्मादिभ्योऽधिकं पात्रं केशवानुग्रहस्य या जननी सर्वलोकानां सा लक्ष्मीर्मे प्रसीदतु। विश्वोत्पत्तिस्थितिलया यस्या मन्दकटाक्षतः भवन्ति वल्लभा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। यदुपासनया नित्यं भक्तिज्ञानादिकान् गुणान् समाप्नुवन्ति मुनयः सा लक्ष्मीर्मे प्रसीदतु। अनालोच्यापि यज्ज्ञान मीसादन्यत्र सर्वदा समस्तवस्तुविषयं सा लक्ष्मीर्मे प्रसीदतु। अभीष्टदाने भक्तानां कल्पवृक्षायिता तु या सा लक्ष्मीर्मे ददात्विष्टं यजुषङ्घसमर्चिता। एतल्लक्ष्म्यष्टकं पुण्यं यः पठेत् भक्तिमान् नरः भक्तिज्ञानादिलभते सर्वान् कामानुवाप्नुयात्। वैष्णवेभ्यः प्रदातव्यमेतत् स्तोत्रं प्रयत्नतः अवैष्णवाय यो दद्यात् मोहात् स ब्रह्मः भवेत्। यस्याः कटाक्षमात्रेण ब्रह्मरुद्रेन्द्रपूर्वकाः सुराः स्वीयपदान्यापुः सा लक्ष्मीर्मे प्रसीदतु। यानादिकालतो मुक्ता सर्वदोषविवर्जिता अनाद्यनुग्रहाद् विष्णोः सा लक्ष्मीर्मे प्रसीदतु। देशतः कालतश्चैव संव्याप्ता च तेन या तथाप्यनुगुणा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। ब्रह्मादिभ्योऽधिकं पात्रं केशवानुग्रहस्य या जननी सर्वलोकानां सा लक्ष्मीर्मे प्रसीदतु। विश्वोत्पत्तिस्थितिलया यस्या मन्दकटाक्षतः भवन्ति वल्लभा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। यदुपासनया नित्यं भक्तिज्ञानादिकान् गुणान् समाप्नुवन्ति मुनयः सा लक्ष्मीर्मे प्रसीदतु। अनालोच्यापि यज्ज्ञान मीसादन्यत्र सर्वदा समस्तवस्तुविषयं सा लक्ष्मीर्मे प्रसीदतु। अभीष्टदाने भक्तानां कल्पवृक्षायिता तु या सा लक्ष्मीर्मे ददात्विष्टं यजुषङ्घसमर्चिता। एतल्लक्ष्म्यष्टकं पुण्यं यः पठेत् भक्तिमान् नरः भक्तिज्ञानादिलभते सर्वान् कामानुवाप्नुयात्। वैष्णवेभ्यः प्रदातव्यमेतत् स्तोत्रं प्रयत्नतः अवैष्णवाय यो दद्यात् मोहात् स ब्रह्मः भवेत्। यस्याः कटाक्षमात्रेण ब्रह्मरुद्रेन्द्रपूर्वकाः सुराः स्वीयपदान्यापुः सा लक्ष्मीर्मे प्रसीदतु।
यानादिकालतो मुक्ता सर्वदोषविवर्जिता अनाद्यनुग्रहाद् विष्णोः सा लक्ष्मीर्मे प्रसीदतु देशतः कालतश्चैव संव्याप्ता च तेन या तथाप्यनुगुणा विष्णोः सा लक्ष्मीर्मे प्रसीदतु ब्रह्मादिभ्योऽधिकं पात्रं केशवानुग्रहस्य या जननी सर्वलोकानां सा लक्ष्मीर्मे प्रसीदतु विश्वोत्पत्तिस्थितिलया यस्या मन्दकटाक्षतः भवन्ति वल्लभा विष्णोः सा लक्ष्मीर्मे प्रसीदतु यदुपासनया नित्यं भक्तिज्ञानादिकान् गुणान् समाप्नुवन्ति मुनयः सा लक्ष्मीर्मे प्रसीदतु अनालोच्यापि यज्ज्ञान मीसादन्यत्र सर्वदा समस्तवस्तुविषयं सा लक्ष्मीर्मे प्रसीदतु अभीष्टदाने भक्तानां कल्पवृक्षायिता तु या सा लक्ष्मीर्मे ददात्विष्टं यजुषङ्घसमर्चिता एतल्लक्ष्म्यष्टकं पुण्यं यः पठेत् भक्तिमान् नरः भक्तिज्ञानादि लभते सर्वान् कामान् वाप्नुयात् वैष्णवेभ्यः प्रदातव्यमेतत् स्तोत्रं प्रयत्नतः अवैष्णवाय यो दद्यात् मोहात् स ब्रह्मः भवेत् यस्याः कटाक्षमात्रेण ब्रह्मरुद्रेन्द्रपूर्वकाः सुराः स्वीयपदान्यापुः सा लक्ष्मीर्मे प्रसीदतु यानादिकालतो मुक्ता सर्वदोषविवर्जिता अनाद्यनुग्रहाद् विष्णोः सा लक्ष्मीर्मे प्रसीदतु देशतः कालतश्चैव संव्याप्ता च तेन या तथाप्यनुगुणा विष्णोः सा लक्ष्मीर्मे प्रसीदतु ब्रह्मादिभ्योऽधिकं पात्रं केशवानुग्रहस्य या जननी सर्वलोकानां सा लक्ष्मीर्मे प्रसीदतु विश्वोत्पत्तिस्थितिलया यस्या मन्दकटाक्षतः भवन्ति वल्लभा विष्णोः सा लक्ष्मीर्मे प्रसीदतु यदुपासनया नित्यं भक्तिज्ञानादिकान् गुणान् समाप्नुवन्ति मुनयः सा लक्ष्मीर्मे प्रसीदतु अनालोच्यापि यज्ज्ञान मीसादन्यत्र सर्वदा समस्तवस्तुविषयं सा लक्ष्मीर्मे प्रसीदतु अभीष्टदाने भक्तानां कल्पवृक्षायिता तु या सा लक्ष्मीर्मे ददात्विष्टं यजुषङ्घसमर्चिता एतल्लक्ष्म्यष्टकं पुण्यं यः पठेत् भक्तिमान् नरः भक्तिज्ञानादि लभते सर्वान् कामान् वाप्नुयात् वैष्णवेभ्यः प्रदातव्यमेतत् स्तोत्रं प्रयत्नतः अवैष्णवाय यो दद्यात् मोहात् स ब्रह्मः भवेत् यस्याः कटाक्षमात्रेण ब्रह्मरुद्रेन्द्रपूर्वकाः सुराः स्वीयपदान्यापुः सा लक्ष्मीर्मे प्रसीदतु यानादिकालतो मुक्ता सर्वदोषविवर्जिता अनाद्यनुग्रहाद् विष्णोः
सा लक्ष्मीर्मे प्रसीदतु। देशतः कालतश्चैव संव्याप्ता च तेन या, तथाप्यनुगुणा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। ब्रह्मादिभ्योऽधिकं पात्रं केशवानुग्रहस्य या, जननी सर्वलोकानां सा लक्ष्मीर्मे प्रसीदतु। विश्वोत्पत्तिस्थितिलया यस्या मन्दकटाक्षतः भवन्ति वल्लभा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। यदुपासनया नित्यं भक्तिज्ञानादिकान् गुणान् समाप्नुवन्ति मुनयः सा लक्ष्मीर्मे प्रसीदतु। अनालोच्यापि यज्ज्ञान मीसादन्यत्र सर्वदा, समस्तवस्तुविषयं सा लक्ष्मीर्मे प्रसीदतु। अभीष्टदाने भक्तानां कल्पवृक्षायिता तु या, सा लक्ष्मीर्मे ददात्विष्टं यजुषङ्घसमर्चिता। एतल्लक्ष्म्यष्टकं पुण्यं यः पठेत् भक्तिमान् नरः भक्तिज्ञानादि लभते सर्वान् कामानुवाप्नुयात्। वैष्णवेभ्यः प्रदातव्यमेतत् स्तोत्रं प्रयत्नतः। अवैष्णवाय यो दद्यात् मोहात् स ब्रह्मः भवेत्। यस्याः कटाक्षमात्रेण ब्रह्मरुद्रेन्द्रपूर्वकाः सुराः स्वीयपदान्यापुः सा लक्ष्मीर्मे प्रसीदतु। यानादिकालतो मुक्ता सर्वदोषविवर्जिता, अनाद्यनुग्रहाद् विष्णोः सा लक्ष्मीर्मे प्रसीदतु। देशतः कालतश्चैव संव्याप्ता च तेन या, तथाप्यनुगुणा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। ब्रह्मादिभ्योऽधिकं पात्रं केशवानुग्रहस्य या, जननी सर्वलोकानां सा लक्ष्मीर्मे प्रसीदतु। विश्वोत्पत्तिस्थितिलया यस्या मन्दकटाक्षतः भवन्ति वल्लभा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। यदुपासनया नित्यं भक्तिज्ञानादिकान् गुणान् समाप्नुवन्ति मुनयः सा लक्ष्मीर्मे प्रसीदतु। अनालोच्यापि यज्ज्ञान मीसादन्यत्र सर्वदा, समस्तवस्तुविषयं सा लक्ष्मीर्मे प्रसीदतु। अभीष्टदाने भक्तानां कल्पवृक्षायिता तु या, सा लक्ष्मीर्मे ददात्विष्टं यजुषङ्घसमर्चिता। एतल्लक्ष्म्यष्टकं पुण्यं यः पठेत् भक्तिमान् नरः भक्तिज्ञानादि लभते सर्वान् कामानुवाप्नुयात्। वैष्णवेभ्यः प्रदातव्यमेतत् स्तोत्रं प्रयत्नतः। अवैष्णवाय यो दद्यात् मोहात् स ब्रह्मः भवेत्। यस्याः कटाक्षमात्रेण ब्रह्मरुद्रेन्द्रपूर्वकाः सुराः स्वीयपदान्यापुः सा लक्ष्मीर्मे प्रसीदतु। यानादिकालतो मुक्ता सर्वदोषविवर्जिता, अनाद्यनुग्रहाद् विष्णोः सा लक्ष्मीर्मे प्रसीदतु। देशतः कालतश्चैव संव्याप्ता च तेन या,
तथाप्यनुगुणा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। ब्रह्मादिभ्योऽधिकं पात्रं केशवानुग्रहस्य या जननी सर्वलोकानां सा लक्ष्मीर्मे प्रसीदतु। विश्वोत्पत्तिस्थितिलया यस्या मन्दकटाक्षतः भवन्ति वल्लभा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। यदुपासनया नित्यं भक्तिज्ञानादिकान् गुणान् समाप्नुवन्ति मुनयः सा लक्ष्मीर्मे प्रसीदतु। अनालोच्यापि यज्ज्ञान मीसादन्यत्र सर्वदा समस्तवस्तुविषयं सा लक्ष्मीर्मे प्रसीदतु। अभीष्टदाने भक्तानां कल्पवृक्षायिता तु या सा लक्ष्मीर्मे ददात्विष्टं यजुषङ्घसमर्चिता। एतल्लक्ष्म्यष्टकं पुण्यं यः पठेत् भक्तिमान् नरः भक्तिज्ञानादि लभते सर्वान् कामानुवाप्नुयात्। वैष्णवेभ्यः प्रदातव्यमेतत् स्तोत्रं प्रयत्नतः। अवैष्णवाय यो दद्यात् मोहात् स ब्रह्मः भवेत्। यस्याः कटाक्षमात्रेण ब्रह्मरुद्रेन्द्रपूर्वकाः सुराः स्वीयपदान्यापुः सा लक्ष्मीर्मे प्रसीदतु। यानादिकालतो मुक्ता सर्वदोषविवर्जिता अनाद्यनुग्रहाद् विष्णोः सा लक्ष्मीर्मे प्रसीदतु। देशतः कालतश्चैव संव्याप्ता च तेन या तथाप्यनुगुणा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। ब्रह्मादिभ्योऽधिकं पात्रं केशवानुग्रहस्य या जननी सर्वलोकानां सा लक्ष्मीर्मे प्रसीदतु। विश्वोत्पत्तिस्थितिलया यस्या मन्दकटाक्षतः भवन्ति वल्लभा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। यदुपासनया नित्यं भक्तिज्ञानादिकान् गुणान् समाप्नुवन्ति मुनयः सा लक्ष्मीर्मे प्रसीदतु। अनालोच्यापि यज्ज्ञान मीसादन्यत्र सर्वदा समस्तवस्तुविषयं सा लक्ष्मीर्मे प्रसीदतु। अभीष्टदाने भक्तानां कल्पवृक्षायिता तु या सा लक्ष्मीर्मे ददात्विष्टं यजुषङ्घसमर्चिता। एतल्लक्ष्म्यष्टकं पुण्यं यः पठेत् भक्तिमान् नरः भक्तिज्ञानादि लभते सर्वान् कामानुवाप्नुयात्। वैष्णवेभ्यः प्रदातव्यमेतत् स्तोत्रं प्रयत्नतः। अवैष्णवाय यो दद्यात् मोहात् स ब्रह्मः भवेत्। यस्याः कटाक्षमात्रेण ब्रह्मरुद्रेन्द्रपूर्वकाः सुराः स्वीयपदान्यापुः सा लक्ष्मीर्मे प्रसीदतु। यानादिकालतो मुक्ता सर्वदोषविवर्जिता अनाद्यनुग्रहाद् विष्णोः सा लक्ष्मीर्मे प्रसीदतु। देशतः कालतश्चैव संव्याप्ता च तेन या तथाप्यनुगुणा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। ब्रह्मादिभ्योऽधिकं पात्रं
केशवानुग्रहस्य या जननी सर्वलोकानां सा लक्ष्मीर्मे प्रसीदतु। विश्वोत्पत्तिस्थितिलया यस्या मन्दकटाक्षतः भवन्ति वल्लभा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। यदुपासनया नित्यं भक्तिज्ञानादिकान् गुणान् समाप्नुवन्ति मुनयः सा लक्ष्मीर्मे प्रसीदतु। अनालोच्यापि यज्ज्ञान मीसादन्यत्र सर्वदा समस्तवस्तुविषयं सा लक्ष्मीर्मे प्रसीदतु। अभीष्टदाने भक्तानां कल्पवृक्षायिता तु या सा लक्ष्मीर्मे ददात्विष्टं यजुषङ्घसमर्चिता। एतल्लक्ष्म्यष्टकं पुण्यं यः पठेत् भक्तिमान् नरः भक्तिज्ञानादि लभते सर्वान् कामानुवाप्नुयात्। वैष्णवेभ्यः प्रदातव्यमेतत् स्तोत्रं प्रयत्नतः अवैष्णवाय यो दद्यात् मोहात् स ब्रह्मः भवेत्। इति श्री यदुपत्याचार्यकृतं श्रीमहालक्ष्म्यष्टकं श्रीलक्ष्म्यार्पणमस्तु। ओम श्रीलक्ष्म्यै नमः।